Ram Ram Ram. Can we start? Madam, yes. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। इदानीं पारायणाभ्यासं कुर्मः। From Sutra 81. Arun Kumar Mahodaya. Madam, I'll say from 101. Yesterday I said 81 to 100. Today I'll say from 101 to 120. Okay. Oh. Then Tripura Sundari Bhagini. Ram Ram. Ram Ram Ram. From 81 to Daiva yajna shauchi vrikshi satya mrigrikante vidhibhyo nanyatarasyam. once again, Bhagini. दैव यज्ञशौचि वृक्षि सात्य मुग्रि कांठे विद्धिभ्योऽन्यतरस्याम्। दैव यज्ञ शौचि वृक्षि सात्य मुग्रि कांटे विद्धिभ्योऽन्यतरस्याम्। Once again, Bhagini. दैव यज्ञि शौचि वृक्षि सात्य मुग्रि कांटे विद्धिभ्योऽन्यतरस्याम्। सम्यक्। समर्थानां प्रथमाद्वा प्राग्दिव्यतोऽर्ण अश्वपत्यादिभ्यश्च दित्यादित्यपत्युत्तरपदानन्यः पत्युत्तरपदान्यः उत्सादिभ्योऽन् स्त्रीपुंसाभ्यां नै स्ननौ भवनात् स्त्रीपुंसाभ्यां नै स्ननौ भवनात् द्विगोर्लुगनपत्ये गोत्रे लुगची यूनि लुक् पक्फिन्नोरन्यतरस्याम्। तस्यापत्यम् एको गोत्राद्यून्यस्त्रियाम् अथ इन बाह्वदिभ्यश्च सुधातुरङ्कञ्च गोत्रे कुञ्जादिभ्यश्चन् नाडादिभ्यः पख हरितादिभ्योऽन्यः तेनिनोश्च। अलं भगिनि। धन्यवादः। धन्यवादः। इदानीम् अरुण कुमार महोदय। महोदय। यञिनोश्च शरद्वत्
शरद्वत् शरद्वच्छुनक यञ्योश्च शरद्वच्छुनकदर्भात् बृहवत्साग्रायणेषु द्रोणपर्वत जीवन्तादन्यतरस्याम् अनृष्यानन्तर्ये विदादिभ्योन् गर्गादिभ्योऽयञ् मधुभब्रुवोर्ब्राह्मणकौशिकयोः कपिबोधादाङ्गिरसे वतण्डा च लुक्स्त्रिया वतण्डा च लुक्स्त्रियाम् अश्वादिभ्यः फञ्ज भर्गात्रैगर्ते शिवादिभ्योन् अवृद्धाभ्यो नदीमानुषीभ्यः तन्नामिकाभ्यः ऋष्यन्दकवृष्णिकुरुभ्यश्च वृष्यन्दक मातुरुत्सङ्ख्या सम्भद्रपूर्वायाः कन्यायाः कनीन च विकर्णशृङ्गच्छगलात् विकर्णशृङ्गच्छगलात् वत्सभरद्वाजातृषु पीलाया वा ढक्चमण्डूकात् स्त्रीभ्यो ढक् व्यचः सम्यक् वेङ्कटरामन् महोदयः व्यचः एकनिमिषं भगिनि नमस्ते नमस्ते कुतः द्व्यचः इतश्चानिनः ततः 121 120 वा 121 द्वयच्चः इतश्चान्निन्यः शुभ्रादिभ्यश्च विकर्णकुशिताकात् काश्यपे once again विकर्णकुशितकात् काश्यपे विकर्णकुशितकात् काश्यपे भ्रुवो वुक्स भ्रुवो वुक्च कल्याण्यादीनामिनङ् कुलटाया वा छटकाया ऐरक् गोदाया द्रक् आरगुदीचां शूद्राभ्यो वा पितृष् वसुष्छन् डकीलोपः मातृष्वसुष चतुष्पाद्भ्यो दृष्ट्यादिभ्यश्च राजश्वशुराद्यत् क्षत्रागः कुलाकः अपूर्वपदादन्यतरस्यां यद्दकन्यो महाकुला दुष्कला अलम महोदय सम्यक् धन्यवादः श्यामला भगिनी नमस्ते महोदय नमस्ते नमस्ते महाकुलादज्ञकञौ दुष्कुलाढक स्वसुश्छः भ्रातुर्व्यच्च सपत्ने रेवत्यादिभ्यष्टक गोत्रास्त्रिया
कुत्सने न च वृद्धाठक् सैवीरेषु बहुलम् सौवीरेषु बहुलम् सौवीरेषु बहुलम् स्वेच्छच्च फाण्टाहृति मिमताभ्यां न भिन्नौ कुर्वादिभ्योऽन्यः सेनान्तरलक्ष Rebha is not there, सेनान् Bhagini. ओके सेनान्तलक्षणकारिभ्यश्च उदीचामिं टिकादिभ्यः कार्मार्याभ्यां च अणोद्यचः उदीचां वृद्धादगोत्रात् वाकिनादीनां कुब्ज पुत्रान्तादान्यतरस्यां प्राचामवृद्धात् फिन् बहुलम् सम्यक् मनोर्जाता ओके धन्यवादः धन्यवादः पद्मावती भगिनी राम भगिनी from मनोर्जाता वै यतो शुक्चा अपत्यं पौत्रप्रभृति गोत्रं जीवति तु वंशे युवा भ्रातरितज्यायसे वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायां योनश्च कुत्सायां जनपदशब्दात् क्षत्रियादै शाल्वेय गान्धारिभ्यश्च गान्धारिभ्यां च व्यन्मगधकलिङ्गसूरमासादन् व्यङ्मगधकलिङ्गसूरमसादन् सन् वृद्धेत् कोसलाजादञ् तो कुरुणादिभ्यो ण्यः साल्वावयव प्रत्यग्रथ कलकूटाश्मकादिन् ते तद्राजाः कम्बोजाल्लुक् स्त्रियामवन्ति कुन्ती कुरुभ्यश्च अतश्च न प्राच्य भर्गादियौदेयादिभ्यः द्विगोषिद्गौरादिवाहो दैवयज्ञयोरद्व्यचो महाकूलान् मनोर्जातावष्टादश इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः सम्यक् धन्यवादः इदानीं व्यास इति from 81 80 दैवयज्ञशौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्यां समर्थानां प्रथमाद्वा प्राग्दीव्यतोन् अश्वपत्यादिभ्यश्च दित्यादित्यादित्यपत्युत्तरपदान्यः उत्सादिभ्यो स्त्रीपुंसाभ्यान्नैसंयो भवनात् द्विगोर्लुगनपत्ये इतोपि एकवारं स्त्रीपुंसाभ्यां नञ्संयो भवनात्
नैन्स्नयं भवनात् द्विगोर्लुगनपत्ये गोत्रे लुगचि यूनि लुक् पक्भिञोरन्यतरस्यां तस्यापत्यम् एको गोत्रे गोत्राद्यून्यतरस्याम् अत इङ् गोत्राद्यून्यस्त्रियाम् गोत्राद्यून्यस्त्रियाम् अत इङ् बाह्वादिभ्यश्च सुधातुरकञ्च गोत्रे कृञ्यादिभ्यश्चफञ् नडादिभ्यः फग गोत्रे कुञ्जादिभ्यश्चफन् नडादिभ्यः फग हरितादिभ्योऽन्यः हरितादिभ्योऽन्यः अलम् अनुराधा भगिनी नमस्कारः। नमस्ते भगिनी From यज्ञोश्च 101 yes यञ्योश्च शरद्वज्नकदर्भाद् भृगुवत्साग्रायणेषु जीवन्तादन्यतरस्याम् अनृशानन्तर्येर्बिदादिभ्योऽन्य इतोपि एकवारं भगिनी once again अनृष्यानन्तर्ये बिदादिभ्योऽन्य गर्गादिभ्योऽन्य मधुबभ्रोर्ब्राह्मणकौशिकयोः कपिबोधादाङ्गिरसे वतण्डाच्च लुक्स्त्रियाम् अश्वादिभ्यः फै भर्गात्रे गर्ते शिवादिभ्योऽण अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः ऋष्यन्धकवृष्णिकुरुभ्यश्च मातुरुत्सङ्ख्या सम्भद्रपूर्वायाः कन्यायाः कनीन च विकर्णशृङ्गच्छगलाद् वत्सभरद्वाजात्रिषु पीलाया वा ढक्चमण्डुकात् स्त्रीभ्यो ढक्चमण्डूकात् स्त्रीभ्यो ढक् अलं भगिनी उत्तमं सम्यक् धन्यवादः। सुजाता भगिनी नमस्ते भगिनी। नमस्ते व्यचः इतश्चान्यः शुभ्रादिभ्यश्च विकर्णकुशीतकात् काश्यपे ध्रुवो वुक्च कल्याण्यादीनामिनं कुलटाया वा चटकाया ऐरक बोधाया ड्रक आरगुदीचां क्षुद्राभ्यो वा पितृश्वसुश्चन ढकिलोपः मातृश्वसुश्च चतुष्पाद्भ्यो ढञि वृष्ट्यादिभ्यश्च राजश्वशुराद्यत क्षत्राद्गः कुलाद्कः अपूर्वपदादन्यतरस्यां यड्डकयं महाकुलादै सम्यक् धन्यवादः। श्रीविद्या भगिनी अपूर्वपदादन्यतरस्य राम अपूर्वपदादन्यतरस्य यड्ढकन्यौ महाकुलादन्धन्यौ दुष्कुलाढ्ढक स्वसुष्ठः भ्रातुर्व्यच्च व्यंसपत्नी रेवत्यादिभ्यष्ठक गोत्रस्त्रियाः कुत्सनेन च वृद्धाढ्ढक्सौ वीरेषु बहुलं फेष्ठ च फाण्टाहृतिनिमताभ्यान्नखिन्यौ कुर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च उदीचामिन्य
तिकादिभ्यः फिङ् कौसल्यकार्मार्याभ्याम् च अणोद्यचः उदीचाम् वृद्धादगोत्रात् वाकिनादीनाम् कुब्ज पुत्रान्तादन्यतरस्याम् प्राचामवृद्धात् बहुलम् राम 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 सुब्बराव महोदय आं महोदय नमस्कारः। नमस्कारः आं महोदय कुत्र 161 मनोर्जातावन्यतौ आं महोदय मनोर्जातामय्यतो शुक् च अपत्यं पौत्रप्रभृतिगोत्रं जीवति तु वंश्ये युवा भ्रातरि च जायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायां योनश्च कुत्सायां जनपदशब्दात् क्षत्रियादै साल्वेयगान्धारिभ्यां च द्वै मगधकलिङ्गसूरमसादन् वृद्धेत् कौसलाजादायङ् कुरुनादिभ्योऽन्यः साल्वा वयवपृच्यग्रथकलकोटाश्मकादि ते तद्राजाः कम्बोजा लुक् स्त्रियामवन्ति कुन्ति कुरुभ्यश्च अतश्च न प्राच्यवर्गादि यौदेयादिभ्यः इति अष्टम पाणिनि सूत्रपाठे अष्टाध्याये महोदय लास्ट लाइन न्याद्विगोषित गौरादिवाहो न्यादिगोषि न प्राच्यवर्गादि यौधेयादिभ्यः that is good महोदय that is last न्याद्विगोषित गौरादिवाहो दैव यज्ञेयनिनोर्द्व्यचो न्याद्विगो ओके न्याद्विगोषं षद्गौरादि वाहो दैव यज्ञि ययियोर्द्वयो महाकुलान् मनोर् द्व्यचो महाकुलान् मनोर्जातौ अष्टादश इति पाणिनि सूत्रपाठे अष्टाध्याये चतुर्थाध्याये प्रथमः पादः। सम्यक् अन्ये केऽपि सन्ति वा? Ma'am Bhagini, Sampurnam Bhagini. Yesterday also I didn't do that Bhagini. Okay. From 81 Bhagini. Astu Bhagini. Daivayagni, Shauchi, Vrikshi, Satya, Mugri, Kante, Viddibhyo, Anyatarasyam, Samarthanam, Pratamatva, Pragdivya, Ton, Ashwapatyaदिभ्यश्च दित्यादित्य पत्युत्तरपदान्यः उत्सादिभ्योऽन्यन् उत्सादिभ्योऽन्य स्त्रीपुंसाभ्यां स्नौ भवनात् नन्यस्नौ भवनात् नन्यनौ भवनात् द्विगो सकार is there Bhagini. नन्यस्नौ भवनात् स्नौ भवनात् द्विगोर्लुगनपत्ये गोत्रे लुगचि युनि लुक् पक्ति पञ्ञोरन्यतरस्यां तस्यापत्यम् एको गोत्रे गोत्राद्युन्य
यून्यत्र त्रस्यां त्रयां गोत्राद्यून्यस्त्रियाम् युन्यस्त्रियाम् अथ ञिन् बाघादिभ्यश्च बाह्वादिभ्यश्च बाघ्वादि बाघ्वादिभ्यश्च सुधातुरकं च गोत्रे कुञ्जादिभ्य शपन् नडादिभ्य भगिनी गोत्रे कुञ्जादिभ्यष्ट्फञ् गोत्रे कुञ्जादिभ्य क्षपन् नडादिभ्य पख हरितादिभ्योऽन्यः यञिनोश्च अलम् शरत् अलम् सम्यक् धन्यवादः अलम् भगिनी धन्यवादाः अन्ये केऽपि सन्ति वा पठामि वा? आम् यनिनोश्च नमस्कारः भगिनि नमस्कारः यनिनोश्च चुनकदर्भात् भृगुवत्साग्रायणेषु द्रोणपर्वतजीवन्तादन्यतरस्याम् अनृष्यानन्तर्ये विदादिभ्योऽन्य गर्गादिभ्योऽयञ मधुबभ्रुवोर्ब्राह्मणकौशिकयोः कपिबोधादाङ्गीरसे वतण्डाच्च लुक्स्त्रियाम् अश्वादिभ्यः पञ् बर्खात्रैगर्ते शिवादिभ्योऽण अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः ऋष्यन्धकवृष्णिकुरुभ्यश्च मातुरुत्सङ्ख्यासम्भद्रपूर्वायाः कन्यायाः कनीन च विकर्णशृङ्गच्छगलाद्वत्सभरद्वाजात्रिषु पीलाया वा ढक् च मण्डूकात् स्त्रीभ्यो ढक् द्व्यचः इतश्च अलम् अलम् सम्यक् धन्यवादः भगिनि धन्यवादाः अन्ये केऽपि पठन्ति वा अहं पठामि आम् द्व्यचः 121 द्व्यचः इतश्चानन्यः शुभ्रादिभ्यश्च विकर्णकुशीतकात्तकास्यपे भ्रुवोवुक् च कल्याण्यादीनामिनं कुलटाया वा चटकाया ऐरक् गोधाया ढक् आरगुदीचां क्षुद्राभ्यो वा पितृश्वसुश्चन् ढकिलोपः मातृश्वसुश्च चतुष्पाद्भ्यो ढञ् ऊपर करोतु अपूर्व दृष्ट्यादिभ्यश्च चतुष्पाद्भ्यो ढञ् दृष्ट्यादिभ्यश्च चतुष्पाद्भ्यो ढञ् गुष्ठ्यादिभ्यश्च गृष्ट्यादिभ्यश्च राजस्वसुराद्यत् क्षत्राद्वः कुलात्स्वः क्षत्राद्घः कुलात्खः अपूर्वपदादन्यातरस्यां यड्ढकयो महाकुलादैकयो दुष्कुलाढक् सम्यक् अन्ये केऽपि अहं वदामि वा आम् नमो नमः भगिनी राम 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 महोदय राम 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 महाकुलादैखन्यो महाकुलादैडङ्खयो
महाकुलादङ्खयो दुष्कुलादक स्वशुषः भ्रातुर्व्यच्च व्यंसपत्ने रेवत्यादिभ्यष्टक गोस्त्रिया कृष्णे गोत्रस्त्रियाः गोत्र गोत्रस्त्रिया कृष्णेन च वृद्धाटक कुत्सनेन च गोत्रस्त्रिया कुत्सनेन च वृद्धाटक सौवीरेषु बहुलं प्रेष्ठ च फाण्टारतिमिमताभ्यां नभिन्यौ कुर्वादिभ्योऽन्यः सेनान्तलक्षणकारिभ्यश्च उदीचामितिकादिभ्यः फिन् कौसल्यकार्मार्याभ्याञ्च अणोद्वैचः अणोद्वैचः उदीचां वृद्धादगोत्रात् वाकीनादीनां कुब्ज पुत्रान्तादन्यतरस्यां प्राचामवृत्तात् फिन्बहुलं मनोर्जाता वै यतो शुक्च अपत्यपौत्रप्रभृतिगोत्रं जीवति तु वंशे युवा भ्रातरि अस्तु धन्यवादः धन्यवादाः। अस्तु, अन्ये के पठन्ति? अन्ये केऽपि पारायणं कुर्वन्ति वा? नमस्कार महोदये, अहं नमस्कारः। पठामि वा? आम्, कुतः आरम्भम्? अपत्यं पौत्र मनोर्जाता वैन्यतौ ततः एव मनोर्जाता वैन्यतौ शुक्च अपत्यं पौत्रप्रभृतिगोत्रं जीवति तु वंश्ये युवा भ्रातरि च ज्यायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायां यूनश्च कुत्सायां जनपदशब्दात् क्षत्रियाधै साल्वेयगान्धारिभ्याञ्च सूरमसादन वृद्धे कोसलाजाताज्ञं कुरुणादिभ्योऽन्यः कलकूटाश्मकाधिं ते तद्राजाः कम्बोजाल्लुक् स्त्रियामवन्ति कुन्तिकुरुभ्यश्च अतश्च न प्राच्य भर्गादि यौधेयादिभ्यः न्याब्द्विगोश्चिद्गौरादिवाहो दैवयज्ञियनिनोद्व्यचो महाकुलान् मनोर्जातावष्टादश इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः। सम्यक्, धन्यवादः। धन्यवादः। अस्तु, अद्य पारायणाभ्यासम् अत्र स्थगयामः। इतः परं पाठः भविष्यति। धन्यवादाः। एकं क्षणं, मम ध्वनिः सम्यक् श्रूयते वा? आमण्ण श्रूयते। राम राम।
विहान इदानीं श्रूयते वा? न श्रूयते। इदं प्रारभामहे। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अद्य नूतनः पाठः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः। तेन रक्तं रागात् तेन रक्तं रागात् तेन रक्तं रागात् लाक्षारोचना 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 शकल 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 कर्दमाठक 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 नक्षत्रेण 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 युक्तः कालः युक्तः कालः युक्तः कालः लुबविशेषे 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 संज्ञायां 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 श्रवण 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 अश्वत्थाभ्याम् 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 द्वन्द्वाच्छः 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 दृष्टं साम दृष्टं साम दृष्टं साम कलेर्ढक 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 वामदेवात् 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 द्यड्यौ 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 परिवृतो रथः परिवृतो रथः परिवृतो रथः पाण्डुकम्बलात् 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 इनिः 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 द्वैपवैयाघ्रात् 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 अञ् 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 कौमारापूर्ववचने कौमारपूर्ववचने कौमारपूर्ववचने तत्रोद्धृतम् तत्रोद्धृतं तत्रोद्धृतम् अमत्रेभ्यः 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 स्थण्डिलात् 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 शयितरिव्रते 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 संस्कृतं भक्षाः संस्कृतं भक्षाः संस्कृतं भक्षाः शूलो खाद्यत् शूलो खाद्यत् शूलो खाद्यत् दध्नष्ठक् दध्नष्ठक् दध्नष्ठक्
उदश्वितः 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 अन्यतरस्याम् अन्यतरस्याम् क्षीराढ्ढञ् क्षीराढ्ढञ् ओके म्यूट अनम्यूट करता हूं क्षीराढ्ढञ् क्षीराढ्ढञ् सास्मिन् पौर्णमासीति संज्ञायाम् आग्रहायणी आग्रहायणी अश्वत्थाट्ठक ठक महाप्राण अश्वत्थाट्ठक विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः सास्य देवता कस्येत् शुक्राद्घन अपोनप्त्र अपान्नप्तृभ्याम् घः छ महेन्द्रात् घाणौ च सोमात् त्यण वायु ऋतुपितृ उषसो यत् So here when we combine Vayu Ritu, the pronunciation is Vaibritu. So this pronunciation we should take care. So anyhow, we will be learning in the next classes. Dyava Prithvi. Shunasira. Marutvadagni Shoma. Vastoshpati. Grihamedhachacha. मयापि सम्यक् नोक्तं त्वयापि सम्यक् नोक्तं गृहमेधाच्छ So the second letter or the second syllable is
अल्पप्राण छ च छ च गृहमेधाच्छ च गृहमेधाच्छ च गृहमेधाच्छ च अग्नेर्ढक् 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 कालेभ्यो भववत् कालेभ्यो भववत् कालेभ्यो भववत् महाराज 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 प्रोष्ठपद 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 एकं क्षणं प्रोष्ठपदात् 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 ठञ् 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 पितृव्यमातुल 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 मातामह पितामहाः मातामह पितामहाः मातामह पितामहाः तस्य समूहः तस्य समूहः तस्य समूहः भिक्षादिभ्योन् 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 गोत्रोक्षोष्ट्र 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 उरभ्रराजराजन्य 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 राजपुत्रवत्स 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 मनुष्याजाद्वुञ् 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 केदारात्खञ्च केदाराद्यञ्च केदाराद्यञ्च ठञ्कवचिनश्च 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 ब्राह्मणमाणव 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 वाडवाद्यन् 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 ग्रामजन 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 बन्धु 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 सहायेभ्यस्तल् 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 अत्र सकारः नास्ति वस्तुतः सकारः वक्तव्यः सो काइंडली नोट दिस सहायेभ्यस्तल् अनुदात्तात् अनुदात्तात् अनुदात्तादेरञ् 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 खण्डिकादिभ्यश्च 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 चरणेभ्यो धर्मवत् चरणेभ्यो धर्मवत् चरणेभ्यो धर्मवत् अचित्तहस्तिधेनोष्ठक् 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 केशाश्वाभ्याम् केशाश्वाभ्यां केशाश्वाभ्यां यञ्छौ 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 अन्यतरस्याम् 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 पाशादिभ्यो यः पाशादिभ्यो यः पाशादिभ्यो यः खलगोरथात् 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 इनित्र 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 कट्यचश्च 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 विषयो देशे
विषयो देशे विषयो देशे राजन्यादिभ्यो वुञ् राजन्यादिभ्यो वुञ् भौरिक्याद्यैषु भौरिक्याद्यैषु कार्यादिभ्यः विधल्भक्तलौ विधल्भक्तलौ सोऽस्यादिरिति छन्दसः प्रगाथेषु संग्रामे प्रयोजनयोद्धृभ्यः तदस्यां प्रहरणम् इति क्रीडायाण्णः घञः सास्यां क्रियेति ञः तदधीते तद्वेद क्रतूक्थादि सूत्रान्ताट्ठक् क्रमादिभ्यो वा क्रमादिभ्यो वुन् अनुब्राह्मणादिनिः वसन्तादिभ्यष्ठक् प्रोक्ताल्लुक् सूत्राच्चकोपधात् छन्दो ब्राह्मणानि च तद्विषयाणि तदस्मिन् अस्तीति देशे तन्नाम्नि तेन निर्वृत्तम् तस्य निवासः अदूरभवश्च ओरञ् मतोश्च बह्वजङ्गात् बह्वचः कूपेषु उदक्च विपाशः संकलादिभ्यश्च स्त्रीषु सौवीर
स्त्रीषु सौवीर स्त्रीषु सौवीर साल्वप्राक्षु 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 सुवास्त्वादिभ्यः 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 अण् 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 रोणी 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 कोपधाच्च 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 बुञ्छन्कठजिलसे उञ्छन्कठजिल बुञ्छन्कठच उञ्छन्कठच उञ्छन्कठच इलसेनि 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 रढञ्यय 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 फक्थिङ्य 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 कक्ठकः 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 अरिहणकृशाश्व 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 ऋष्यकुमुद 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 काशतृणप्रेक्षा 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 अश्मसखिसङ्काश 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 बलपक्षकर्ण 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 सुतङ्गमप्रगदिन्व सुतङ्गमप्रगदिन् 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 वराहकुमुदादिभ्यः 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 जनपदे लुप् जनपदे लुप् जनपदे लुप् धन्यवादाः एतेन अस्याः कक्षायाः समाप्तिः we will meet in the next class tomorrow we will have the class धन्यवादाः नमस्काराः लोकाः धन्यवादः समस्ताः महोदय राम राम विनाक्षरसाम् कृत्स्नो व्याकरणं प्रोक्तं तस्मै पाणिनये नमः नमो नमः महोदय राम राम राम